दौर्मन्त्र्यान् नृपतिर्विनश्यति यतिः सङ्गात् सुतो लालनात् विप्रो नध्ययनात् कुलं कुतनयाच्छीलं खलोपासनात् ह्रीर्मद्यादनवेक्षणादपि कृषिस्नेहः प्रवासाश्रयात् मैत्री चाप्रणयात् समृद्धिरनयात् त्यागप्रमादात् धनम्। सर्वेभ्यः प्रणतयः। आदौ पदच्छेदं पश्यामः। दौर्मन्त्र्यात् नृपतिः विनश्यति यतिः सङ्गात् सुतः लालनात् विप्रः अनध्ययनात् कुलं कूतनयात् शीलं खलोपासनात् ह्रीः मद्यात् अनवेक्षणात् अपि कृषिः स्नेहः प्रवासाश्रयात् मैत्री च अप्रणयात् समृद्धिः अनयात् त्यागप्रमादात् धनम्। अत्र कविः केचन विषयाः कानिचन वस्तूनि काश्चन व्यक्तयः नाशं प्राप्नुवन्ति। तस्य हेतुः कः, प्रत्येकस्य नाशस्य हेतुः कः इति विषयम् अत्र निरूपयति। एकैकशः वयं पश्यामः। प्रथमं तावत् सः वदति दौर्मन्त्र्यात् नृपतिः विनश्यति। दौर्मन्त्र्यात् दुर्मन्त्र शब्देन शञ् प्रत्ययः योजितः। दुष्टः मन्त्रः यस्य सः दुर्मन्त्रः तस्य भावः दौर्मन्त्र्यम्। मन्त्रणा तु मन्त्रिभिः क्रियते। यदि मन्त्रिणः सम्यक् मन्त्रणां न कुर्वन्ति तर्हि नृपतेः हानिः भवति। नृपः मन्त्रिभिः सह मन्त्रणां करोति। यदि मन्त्रिणः सूचनाः सम्यक् न ददति तर्हि नृपः सम्यक् निर्धारं कर्तुं न शक्नोति। अतः यदि मन्त्रणां सम्यक् न करोति नृपतिः तस्य विनाशः भवति। नृपतिः नाम राजा, नृणां पतिः, पाति इति पतिः। मन्त्रः इत्युक्ते मन्त्र्यते इति मन्त्रः। वेदभेदे गुप्तवादे मन्त्रः इति कोशकारः वदति। मन्त्रः बहु मुख्यः राजकारणे। तस्य उपरि एव राज्ञः भविष्यं भवति। प्रजापालनं वा भवतु शत्रुविनाशः वा भवतु मन्त्रणम् अनिवार्यम्। यदि मन्त्रणमेव दुष्टं भवति तर्हि सः निश्चयेन विनाशं प्राप्नोति। अस्तु, द्वितीयं पश्यामः। यतिः सङ्गात् विनश्यति। यतिः नाम ये निर्जितेन्द्रियग्रामा यतिनो यतयश्च ते। येषाम् इन्द्रियाणाम् उपरि नियन्त्रणमस्ति ते यतयः, मुनयः, ऋषयः, सन्न्यासिनः। ते कथं विनश्यन्ति? सङ्गात्। सङ्गः नाम मेलके सङ्गसङ्गमौ। विषयवस्तुभिः सङ्गः अथवा जनैः सह सम्पर्कः, तेन तेषां
तपोनाशः भवति, तेषां साधना नाशः भवति। अतः संगः यतिभिः त्यक्तव्यः इति भगवद्गीतायामपि उक्तमस्ति। संगात् संजायते कामः, कामात् क्रोधोऽभिजायते। तत्र विकृतयः भवन्ति, विकृतिपरम्परा एव भवति अनन्तरम्। अतः संगेन यतिः विनश्यति। सुतः लालनात्, सुतः नाम आत्मव्यस्तनयः सूनुः, सुतः पुत्रः स्त्रियां त्वमी। पुत्रः, पुत्रः कथं नश्यति? लालनात् नश्यति। अतिप्रीतिदर्शनेन सः नश्यति। यदा पुत्रः दुष्कार्यं करोति तदा यदि पितरौ तं न बोधयतः सम्यक्, तर्हि तस्य नाशः भवति। अत एव उक्तम् अन्यस्मिन् सुभाषिते, लालनात् बहवो दोषाः, ताडनात् बहवो गुणाः, तस्मात् पुत्रञ्च शिष्यञ्च ताडयेत् न तु लालयेत्। अन्यदेकं सुभाषितं वदति, लालयेत् 5 वर्षाणि 10 वर्षाणि ताडयेत्। 5 वर्षपर्यन्तं लालनं कर्तुं शक्यं, परन्तु अनन्तरं 10 वर्षाणि यावत् मुख्यतया विद्याभ्याससन्दर्भे तत्र अनुशासनम् आवश्यकं जीवने। तदर्थं ताडनम् अपि अनिवार्यं भवेत्। लालनात् अनुशासनम् आनेतुं कष्टं भवति। अतः तत्र अतिलालनं न करणीयम् इति कवेः अभिप्रायः। अस्तु, अग्रे विप्रः अनध्ययनात्। विप्रः कथं नश्यति? अनध्ययनात्। विप्रः नाम कः? विप्रश्च ब्राह्मणोऽसौ षट्कर्मा यागादिभिर्व्रतः। यः यागादिभिः व्रतः अस्ति सः विप्रः इति उच्यते। तत्र जन्मना जायते शूद्रः, संस्कारात् द्विज उच्यते, वेदाभ्यासी भवेत् विप्रः, ब्रह्म जानाति स ब्राह्मणः इत्यपि पद्यं वर्तते। अन्यदेकं सुभाषितं वदति, वेदवेदाङ्गतत्त्वज्ञो विप्रः सर्वत्र पूज्यते, अनधीतश्रुतिर्विप्रः सभामध्ये न शोभते। यः अनधीतश्रुतिः अस्ति, वेदाध्ययनं न करोति, तादृशः विप्रः न शोभते सभामध्ये, सः नश्यति। तत्र अध्ययनान्ते गुरुः सर्वदा उपदिशति, स्वाध्यायान्मा प्रमदः, स्वाध्यायप्रवचनाभ्यां न प्रमदितव्यम् इत्यादयः उपदेशाः दीयन्ते शिष्याय। अध्ययनम् अनिवार्यं विप्राय। विप्रेण अध्ययनं नित्यकर्म इव करणीयम्, नो चेत् तस्य विनाशः भवति। विद्यया याति विप्रत्वम्। यदि विद्यायाः नाशः भवति, तस्य संरक्षणं न भवति अध्ययनद्वारा, तर्हि विप्रत्वमेव नश्यति।
कुलं कूतनयात्। कुलं कथं नश्यति? कूतनयात्। तनोति विस्तारयति कुलम् इति तनयः। आत्मजस्तनयः सूनुः इत्यपि उक्तम्। कुत्सितः तनयः कुतनयः। दुष्टः। यदि सुपुत्रः अस्ति सः कुलदीपकः भवति। कुपुत्रः कुलं नाशयति। कुपुत्रस्तु कुले जातः स्वकुलं नाशयेत् परम् एवमुक्तम्। अतः कुलस्य नाशः कुतनयेन भवति। शीलं खलोपासनात्। शीलं स्वभावे सद्वृत्ते। सद्वृत्तं कथं नश्यति? खलोपासनात्। खलानाम् उपासनात् सेवया। खलाः नाम दुष्टाः दुर्जनाः। दुर्जनसेवया शीलं विनश्यति। ह्रीः मद्यात्। ह्रीः नाम लज्जा। मंदाक्षं ह्रीस्त्रपा व्रीडा लज्जा सापत्रपान्यतः। लज्जा कथं नश्यति? मद्यात्। मदिरा कक्ष्ये मध्ये च इति कोशकारः वदति। सुरापानं। यः सुरामत्तः भवति सः निर्लज्जः भवति। किमपि करोति किमपि वदति एवम्। अतः लज्जायाः नाशः मद्येन भवति। अनवेक्षणात् अपि कृषिः। स्त्रियां कृषि पाशुपाल्यं वाणिज्यं चेति वृत्तयः। कृषि नाम काचित् वृत्तिः। कृष् विलेखने इति धातुना निष्पन्नः शब्दः कृषि। कृषिः अनवेक्षणात् नश्यति। यदि सम्यक् अवलोकनं न करोति कृषकः, काले काले यदि कृषिकर्म सम्यक् रीत्या न करोति तर्हि कृषिः नश्यति। पशवः नाशयेयुः। दुष्टाः नाशयेयुः। तस्य पालनं, सस्यानां पालनं कृषकेण करणीयं भवति। तदर्थं सर्वदा अवलोकनं करणीयं भवति। यदि न करोति कृषिः नश्यति। कीटबाधा अपि भवेत् तत्र। तदर्थम् औषधसिञ्चनं करणीयं भवेत्। यदि लक्ष्यमेव नास्ति कृषकस्य तर्हि कृषिः कथम् उत्तमा भवेत्? अस्तु। स्नेहः प्रवासाश्रयात् नश्यति। स्नेहः बान्धव्यं प्रवासाश्रयात् नश्यति। पूर्वकाले एवं सम्पर्कसाधनानि न आसन्। इदानीं तु यत्र कुत्रापि भवतु प्रतिदिनं सम्पर्कं कर्तुं शक्नुमः। तदा पूर्वस्मिन् काले गता व्यक्तिः गता एव पुनः आयाति इति नासीत्। अतः यदि यः कोऽपि परदेशं गच्छति स्नेहः विनश्यति इति कविना उक्तम्। मैत्री च अप्रणयात्। मैत्री मित्रता कथं नश्यति? अप्रणयात्।
प्रणय नाम प्रजनस्यादुपसरः प्रश्रय प्रणयौ समौ। प्रीत्या प्रार्थना करणीया, अनुनयः करणीयः, तदा एव मैत्री तिष्ठति स्थिरं, नो चेत् नश्यति। समृद्धिः अनयात्, नयः नाम नीतिः। यदि अनीतिः भवति, यदि कश्चन अनीत्या व्यवहरति, तर्हि तस्य समृद्धिः नश्यति। कीदृशी वा भवतु समृद्धिः, विद्यासमृद्धिः वा धनसमृद्धिः वा किमपि वा भवतु, समृद्धिः अनयात् नश्यति। कथं व्यवहारः करणीयः इति न जानाति चेत् सः समृद्धः भवितुं नार्हति। अन्ते वदति त्यागप्रमादात् धनं नश्यति। धनं कथं नश्यति इत्युक्ते त्यागप्रमादात्। त्यागो विहापितं दानम् उत्सर्जन विसर्जने इति कोशकारः वदति। प्रमादः नाम प्रमादो नवधानता। अत्र त्यागे प्रमादः। त्यागे दाने यदि प्रमादः क्रियते तर्हि धनं नश्यति। यदि सम्यक् रीत्या त्यागं न करोति, यदि अपात्रदानं करोति, यदि अतिदानं करोति, तर्हि धनं विनश्यति। अतः त्यागः अपि सम्यक् रीत्या करणीयः। तेन धनस्य रक्षणं भवति, नो चेत् धनं नश्यति। एवं भिन्नानि वस्तूनि, भिन्नाः व्यक्तयः, विभिन्नाः विषयाः विभिन्नैः हेतुभिः नाशं प्राप्नुवन्ति। अत्र सर्वत्र दौर्मन्त्र्यात्, संगात्, लालनात् इति पञ्चमी विभक्तिः प्रयुक्ता अस्ति। हेतौ पञ्चमी। एते हेतवः नाशनस्य अथवा विनाशस्य। अत्र विनश्यति इति एकमेव क्रियापदमस्ति, सर्वत्र अन्वेति। अतः दीपकालङ्कारः इति केचन विद्वांसः वदन्ति, अन्ये केचन प्रतिवस्तूपमा इति वदन्ति। शार्दूलविक्रीडितवृत्तमस्ति। एतस्य गायनम् आरम्भे डॉक्टर् विद्वान् कृ गणपतिभट्टमहोदयाः कृतवन्तः सन्ति। अनुसन्धानं महाबलभट्टः गोवा। पुनरेकवारं वयम् अन्वयं पश्यामः। दौर्मन्त्र्यात् नृपतिः, संगात् यतिः, लालनात् सुतः, अनध्ययनात् विप्रः, कूतनयात् कुलं, खलोपासनात् शीलं, मद्यात् ह्रीः, अवेक्षणात् अपि कृषिः, प्रवासाश्रयात् स्नेहः, अप्रणयात् च मैत्री, अनयात् समृद्धिः, त्यागप्रमादात् धनं विनश्यति। अस्तु, धन्यवादः। पुनर्मिलामः।